इति गुह्यतमम् इति गुह्यतमम् शास्त्रम् शास्त्रम् इदमुक्तम् इदमुक्तम् मयानघ एतत् बुद्ध्वा बुद्धिमान् स्यात् बुद्धिमान् स्यात् कृतकृत्यश्च कृतकृत्यश्च भारत भारत इति गुह्यतमं शास्त्रम् इति गुह्यतमं शास्त्रम् इदमुक्तं मयानघ इदमुक्तं मयानघ एतत् बुद्ध्वा बुद्धिमान् स्यात् एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत कृतकृत्यश्च भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मयानघ एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ट्रांसलेशन This is the most confidential part of the Vedic scriptures, O Sinless One, and it is disclosed now by me. Whoever understands this will become wise and his endeavors will know perfection. Hare Krishna.